नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय निथ्याय शुद्धाय दिगम्बराय तस्मै नगराय नमः शिवाय मन्दगिनीसलिलचन्दनचर्चिदाय नन्दीश्वरप्रमदनाथ महेश्वराय मन्दारपुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय मम शिवाय शिवाय गौरीवदनार्जवृन्द सूर्याय दक्षाध्वरनाशनाय श्रीनीलगण्डाय वृषध्वजाय तस्मै शिकाराय मम शिवाय वसिष्ठकुम्भोद्भगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैशानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जडाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगङ्गराय तस्मै नमः शिवाय पञ्चाक्षरमिदं पुण्यं य पडे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते